अथर्वेदे पञ्चमाष्टकेष्टमोऽध्यायः घोरादिहे वयत्सत्यऋणः सुरसिष्वितत् पिबालम् विश्वथा आतनत् रुमन्तश्रामनोजुदारथे एनपृथुपाजसा स चे अश्विनोषसम् युवाभ्या अम्बाजिनीव सोऽप्रति स्तोमा वाजं गोगो यतो ऋषे पुरप्रियाण भूतजे ए पुरमंद्रा पुरोवसोः सुशुषे कण्वा आसो अश्विनां ममहिष्टा वादसातमेषयन्ता शुभस्पतेः गन्ता आरादा शुशो गृहं तासु देवायता शुषे एसुमेत मवितारिणी हृदयेकं आनस्तो ममुपद्रभत्तोऽयं श्येनेभिराशुभिः या तमश्मेभिरश्विना ये भृति परावतो विश्वा निरोचना त्रीन् रक्तो उत नो गोमतीर्ष उत सातेर विपथः सातये सितम् आ नो सुवीरम् सुरथम् रयिम् श्वावती शुभस्पते दस्राहिरण्यवर्तने पिबतम् सोम्यम् अथ अस्मभ्यम् वाजिनी वसु भगवद्भ्यश्च सप्रथाः छर्तिर्यन्तमदाभ्यम् विशुब्रह्म जनानाविष्टन्तो जमागतम् मोश्वा अन्यामुपातम् अस्य पिबतमश्विना युवम् मदस्य चारुणः मध्वोरातस्य अस्मे आवहतम् रयिम् शतवन्तम् सहस्रिणम् विश्वसाहायसम् पुरुत्रादिवान्नराह्वयन्ते मनीषिणाः वागद्भिरश्विनागतम् जनाः सौ रिक्तवर्षिषो अविष्मन्तो अलङ्कृताः ुवाम् हवन्ते अश्विना स्तोमो अस्माकमद्यमायम् स्तो भो वाहिष्ठोऽहन्तमः युवाव्याम्भोद्वश्विना योऽहमाम् मधुसोदृदिराहितो रथदर्षणे तदः पिबतमश्विना तेन नो वाजिनीव सोपश्मेः तोकायशङ्गवेः वहतम्बीव दीरिशाः दिव्या इष उत सिन्धोऽविदा अपद्वारे एव वर्षथः कदा वाहन्तोऽग्र्यो विधत्समुद्रे जहितो नर यद्वाम्रथोऽभिष्पताहत् युगम् कण्ढाः य ना सत्याभिरिप्ताय ह्ये शश्व दूतेर्दशस्य सः ताभिराया यद्वाम् वृषण्सूपे यथा चित्कण्मावतम् प्रियमेतमुपस्तुतम् अत्रिम् शिञ्जारमश्विना यथोदहृत्वे धने शृङ्गोश्वगस्त्यम् यथा वाजेशुसोभरिम् एतावद्वाम् हतो बाभूयो अश्विना गृणन्तः सुम्नमीमहे रथम् हिरण्यबन्धुरम् हिरण्याभिषुमश्विना पाहि स्थाथो दिविस्पृशम् हिरण्ययैवाम्रभिक्षो हिरण्ययाः उभाचक्राहिरण्ययाः येन नो वाजिनीव सोभरावतश्चिदागतम् उपेमाम् सुतिम् मम आबहेथे परागात् पूर्वे रश्नन्तावश्विना त्या आनो अद्युम्नैराश्रवो विराराया तमश्विना पुरुश्चन्द्राना सत्या एहमाम् ऋषि तप्स भोभयो वहन्तु पर्णिनाः अच्छाः स्वद्धरञ्जनम् न सम्भावनुगायसंयिषावर्तते सः न चक्रमभिबाधते षण्यदे न रथेरत्रवत्पाणिभिरश्वना सत्याम् मृगञ्जा आग्रवाम् संस्वदथो वा वृषण्मसो दानः पृङ्कमिषारयिम् दामेः अश्विनासनीनाम् विद्यातन्नवाहानाम् यथा चिच्चैत्यः पशुश्शतमष्ट्राहान्दरत्सहस्रा रण्यसन्दृशो दशराज्ञोऽह अधस्पदा इत्यैत्यस्य कृष्टयश्चर्मन्ना अभितो जनाः माकिरेनापथाद्येनेमेयन्ति चेदयाः अन्यो नेत्सूरिरोह दे भोरिलावत्तरो जनाः महादिन्द्रोज ओजसा पर्जन्यो वृष्टिमाङ्गिव स्तोमैर्वत्सस्य वावृधे प्रयावृतस्य विप्रतः प्रयद्धरन्तबन्धयः विप्राः ऋतस्य माहसा कण्वा इन्द्रयदक्रत स्तोमैर्यज्ञस्य साधनम् चामिब्रुवतःयुधम् भमस्य मन्यवे विशो विश्वानमन्तकृष्टयाः समुद्राये वसिन्धवः ष उभे यत् समवर्तयत् इन्द्रश्चर्मे वरोदसे विषिद्वृत्रस्य लोधसो वज्रेण शतपर्वणा शिरो अपिभेदवृश्मिनाः इमा अभिप्रणो नुमो पावग्रेषु धीतजाः अग्ने शोचिन्न नित्युताः गुहासतीपद्मनाप्रयच्छोचन्तधीतयाः ृतस्य बाहया रतमिन्दशीमहिरलिङ्गो मन्दमश्विनम् प्रब्रह्मपूर्वचित्तये अहमिद्यपितुष्परिमेधामृतस्य जग्रभा अहम् सूर्य इवाजनि अहम् रत्नेन मन्मनागिरः शुम्भामि कण्भवर् येनेन्द्रः शुष्पमित्तरे त्वामिन्दरे चतुष्टुभुः

योदसी महि समेची समजग्रभीरन्द्रदङ्गुह यतयस्ता मृगवोजे च दुष्टु मे दुग्रश्रुते हवम् इमास्त इन्द्रकृष्णयो कृतम् दुहत आशिरम् हेनामृतस्य पिक्षुषीः या इन्द्रप्रस्पस्त्वासागर्भमजक्रिरन् परिधर्मे वसूर्यम् तामिच्छवशस्पते कण्वाः उक्थेन वावृधो वाम् सुदासहिन्दवः तदेदिन्द्रप्रणेदिशुत प्रशस्तिरत्रिवः जग्नो वितन्तसाय्याः आन इन्द्रमहेमिषम् पुरन्नदर्शि गो उत प्रजाम् सुवीर्यम् उत यदा अग्रे भिक्षु प्रदीदयत अभिव्रजन्न उपाकजक्षसम् यदिन्द्रभिळयाप्रराजशिक्षितेः अहाम् अपार ओजसा हन्ताः विष्मतेः रुचय समिन्दुभिः उपरे गिरीणाम् सङ्गते च नदीनाः

उत प्रवृद्धया मतिम् उत ब्रह्मण्याभजन्तुभ्यम् प्रवृद्धवज्रिवः विप्राः अदक्ष्मजीवसेः अभिकण्डाः अनूषदा ओनः प्रवता यतेः इन्द्रम् वनन्मते मतिः इन्द्रमुक्तादिवावृतसमुद्रमिव सिन्धवः अनुत्तमन्युमदरम् आनोहो याहि परावतो हरिभ्याम् हर्यताभ्याः इममिन्द्रस्तम् विभ त्वामिद्वृद्रहन्तमजनाः सो वृत्तवर्षिषः हवन्ते वाजसातये अनुद्वारोदसे उभे दशम् अनुसुमानास इन्दवः मन्दस्वा सुवर्णर उतेन्द्रियडावति मत्स्वास्पतो मते आवृथा न उपत्यवृषाः रुद्रहासोमपातमः ऋषिः वो ऊर्वजा अस्येक ईशा न ओजसा इन्द्रचोष्पूयसेवसो अस्माकम् वासुताम् उपवीतपृष्ठा अभिप्रयाः शतम् वहन्तु हरयः इमाम् सुपूर्व्याम् द्विजम्बतोर्हृतस्य विद्युषी अण्वाः उक्थेन वावृतो इन्द्रविद्यमहेनामते वृणीतमत्याः इन्द्रम् स निश्युरोदरे अरुवाञ्चन्त्वापुरुष्तुतप्रियमेतस्तुता हरेः सोमपेयायवक्षतः शतमहन्तिरिन्दिरे सहस्रम् वर्षावाददे राधाहंस्रियाद्वानाम् त्रीणि शतान्यर्वताम् सहस्रादश गोनाम् ददुष्पज्रायसाम्नेः उदाहानट्कुहोधिष्ट्राहञ्चर्युतो ददत् श्रवसायाद्वन्दनम् प्रयद्वस्त्रिष्टुभविषम् मरुतो विप्रो अक्षरत् विपर्वतेषु राजसा यदङ्गतविषयवोयामम् शुभ्रा अतिथम् विपर्वता अहासत उदेरयन्तवायुभिर्णवाश्रासः प्रश्निमातरः दुःखन्त विद्युषे विषम् वपन्ति मरुतोमिहम् प्रवेहे पयन्ति पर्वतान् यद्यामञ्जान्ति वायुभिः नियद्यामायभो गिरिर्निसिन्धवो विधर्मणे महे शुष्माजये भिरे युष्माम् कुलक्तमूतये युष्मान्दिवाहा हवामहे युष्मान् प्रयत्यध्वरे उदृत्ये अरुणप्सवश्चित्रायामेभिरीयते आश्रा अधिष्णुना आदिवः सृजन्ति लक्ष्मियोजसा पन्थाम् सूर्याजयातवे ते भानुभिर्भितस्थिरे इमाम् मे एव मरुतो गिरमिमम् सोम मृभुक्षणः इमाम् मे एव नहवम् वज्रिणे मधु न्दमुद्रिणम् मरुतो यद्धवो दिवस्सु रायन्तो हवारे आदून उपगन्दन योऽयं यथा सुदानवो रुद्रा रुभुक्षणो रमेः उत प्रदेतसोमदेः आनोहो रयिम् मदच्युतम् पुरुक्षम् विश्वधायसंर्ता मरुतो दिवः अथे एव यत्किरीणायामम् शुभ्रा अजिध्वम् स्वादैर्मन्दुभिः एतावदश्चिदेषाम् सुन्दम् भिक्षेदवर्त्याः अदाभ्यस्य मन्मभिः ये द्रक्साहि वरोदशेतमजुवृष्टिभिः उत्सम् दुहन्तो अक्षितम् उदस्वादेभिरेरलमुद्रथैरुदुवायुभिः उत्सो मयिपृष्टिमातरः येनावदुर्वशयुय्येन कण्वन् धनस्पृतम् राजेषु तस्य धीमहिमाकुवः सुदानवो कृतम् न पिप्युशीर्षाः वर्धाः काण्वस्य मन्मभिः क्व नूनम् सुदानवोप तथा वृत्तवर्हिषः ब्रह्मा को वः स पर्यते अहिष्मयद्धवः पुरा स्तोमेऽभिर्वृत्तर्हिषः ृतस्य समुद्यः सङ्ोणे समसौर्यम् वज्रम् पर्वशोदम् पर्वशोराजिनाः चक्राणावृष्टिवंस्य युध्यतः शुष्ममावन्नुतक्रतुम् अन्विन्द्रम् वृत्रतोर्ये विद्युद्धस्ता अभिद्यवशिप्राशीर्षन्हिरण्यजेः शुभ्राव्यञ्जतश्रिये कुशनायत्पदावद उक्ष्णोरन्ध्रमयातन यौर्नचक्रदद्भिया आनो अमघस्य दावनेष्वैरहिरण्यपाणिभिः देवास उपगन्तन यदेहितः रिणम् नपः सुशोमेणावत्यार्चीके पस्याचक्रयानराः कदा गच्छा समरुत इत्था विब्रह्मवमानम् पार्णीके धर्नाथमानम् कर्धनोऽनम् कथप्रियो यदिन्द्रमजहातन कोपः ओहते, सहोषणो वज्रहस्तैः कण्डाः अग्निम् मरुद्भिः स्तुषे हिरण्यवाचेभिः कोशु पृष्टः प्रयुज्यो नव्यसे सुमिताया प्रवृत्याञ्चित्रवाजान गिरयश्चिन्नि हरे पर्वताश्चिन्निये विरे आक्ष्णया वा नो वहन्त्यन्तरिक्षेण पततः रस्तुपते वयाः अग्निर्हि यानि पूर्यन्दो न सोरोः अर्चिषाः ते भानुविर्विलस्थिरे आ नो विश्वा अभिरोधिभिरश्विनागच्छत युवम् तस्राहिरण्यवर्तने विभतम् सोम्यम् मधु आ नो नैयादमश्विना न ैरन्यपेतसा कविगम्भे रचेतसा आयातस्पर्यान्तरिक्षात् सुवृत्तिभिः पिबाथो अश्विनामधु कण्वाः नाम् सपले सुतम् आनोह यातन्दिव स्पर्यान्तरिक्षादथ प्रिया पुत्रः कण्वस्य वामिह सुषाव सोम्यम् वधो आनोह यातमुपश्रुत्यश्विनामपेतये स्वाहा स्तोमस्य मर्धना प्रकवेतिभिर्नरा यिवाहम् पुरृषयो जुहोरेवसे न आयातमश्विनागतमुपे माम् सुष्ठु दिवश्चिद्रोजनादध्यानो ओगन्तम् स्फुर्विदात्सप्रदेतसा स्तो एभिर्हवनश्रुता इमन्ये पर्या आसतेऽस्मत् पुत्रः कण्वस्य आवाम् विप्रहित्सो मेभिरश्विना अलिप्रावृद्रहन्तमाता नोः भूतम् आयद्वायोषणा रथमतिष्ठत्वादिवसो विश्वा अन्यश्विना युवम् रथितान्यगच्छतम् अतः सहस्रनिर्णया त्सो माम् मधु मत्मजोत्काव्यः कवे गुरुमन्द्रापुरोवसो मनोतरायिणा स्तोमम् मे अश्विनाेरनुषाता आ नो विश्वान्यश्विना धत्तम् राधांस्य ह्रया कृतम् नृत्र्या आवधो मा नोरेण यन्नाः सत्यापरावधि यद्वास्थो अध्यम्बरे अधः सहस्रनिर्णिजा यो राहन्ना सत्या विषर्गेर्भिरु वत्सो अवेत् तस्मै सहस्रनिर्णिजमिषन् धत्वम् घृतश्च्युतम् प्रास्पापोर्जम् घृतश्च्युतमश्विना यच्छत युवम् यो वाम् सुम्नाय दृष्टवत् वसूयाद्दानुनस्पते आ नो ओगन्तम् निशादसेमम् स्तोमम् पुरुभूया कृतन्नः सुश्रियो न रेमादातमभिष्टये राजन्ता विश्वाभिरोतिभिः प्रियमेधा अहोषत गन्दम्विनाशम्भुवायुवम् यो वाहम्भिर्गेर्भिर्वत्सो अवेत् याभिः कण्म् मेधा आदिशियाभिर्वशौरजम् याभिर्गोदाभिर्म याभिर्नरात्रे धरे अस्माम् अश्विना अश्विनाप्रावतम् वाजसातये प्रवां स्तोमा सुवृत्तयोगिनो वर्धन्तश्विना पुरुद्रावृत्र हन्तमाता नोः भूतम् पुरस्पृहाः त्रीणि पदान्यश्विनोः राविः सान्गुहाः परः कवे ऋतस्य पद्मभिरन्वा जीवेभ्यस्तरे ोदमश्विना युवम् वत्सस्य गन्धमभसे प्रास्मै यच्छतमभृगम् पृथच्छर्तिनियुयुत्या हरादयः यदन्तरिक्षेयत्तिवियत्पञ्चमानुषाम् अनुत्तमश्विना एवान्दम् सांस्य परिमावृषो एवेत्काण्वस्य बोधतम् अयम् वाहम् कर्मो अश्विना स्तोमे येन सो अयम् सोमो मधुमान्वाजिमेव सूयेन वृत्तम् जिके एतथः यदप्सु यद्वनस्पतो यदोषजेषु पुरुदम् ससा कृतम् तेन माविष्टमश्विना यन्नाः सत्यापुरण्यथो यत्वादेवभिषज्यथाः अयम् वाहम् वत्सो मतिघर्णविन्नदेवाभिम् तम्यगच्छथः आ नूनमश्विनोर्षि स्तोमञ्चिकेतवामया सोमं मधुमन्तमम् घर्मम् सिञ्चादर्वणि आ नूनम् रघुवर्तनिं रथम् तिष्ठाथो अश्विना आवां स्तोमाः इमे मनभो नुच्य विरल यदवाहन्नासत्योक्थैराहामहे यद्वाणीभिरश्विनेवेत्काण्स्य बोधलम् यजद्वाहङ्गक्षे वा अङ्गुतयज्ञत्वार्गतवाजुहावाचेयत्ताहम् वैन्यः सादनेष्वेदतो अश्विना चेतयेथा यातञ्छर्तिष्पा उत नः परस्प भूतञ्जगत्त्वा उत न स्वरूपा भर्तिस्तोकायतनजायजातम् यद्वा आवायुनाथः समोदसा यदा आदित्ये विररुषसायद्वा विष्णो अर्विभ्रमणे चुतिष्ठसः यदत्याश्विनावहम् भुवे यमाजसादये यद्वृत्स्वदुर्भे सहस्तच्छच्छेष्ठमश्विनौरवाः आ नूनैया आदमश्विने बाहव्यानिवाम्बिता इमे सो मा सो अतिदुर्वशे यदा विमे वृण्वे एषु वावथ यन्ना सत्या परागे अर्वागे अस्ति भेषजम् तेन रोदम् विपदाय प्रचेतसा छर्तिर्वत्साय यच्छतम् अभुक्ष्युप्रदेव्या साकम् वाचाहमश्विनोः या आवर्तेव्या पतिम् विरातिम् मध्येभ्यः प्रभो ओषो अश्विनाप्रदेशोदृते महि प्रयत्नहोतरानुषप्रभदा आयश्रवो अबृहद यदुषो यासि भानुनासंशोर्येण रोचसे आयमश्विनो रथो अवर्तिव्यादिनृपायम् यदाभीदासोऽशमो गावो न दुःक्रमो ग्रहि यद्वा बाणेरनो भजन्तो भजन्तोः अश्विना प्रत्युम्नाय प्रशमसे प्रदृशाख्यायशम्बे प्रदक्षाय प्रचेदसा यन्नो नेऽभिरश्विनापि दुर्योना निषेदसः यद्वासुम्नेऽभिरुख्या यल्स्त्व दीर्घ प्रसल्पनि यद्वादोरो चले दिवः यद्वाहा समुद्रे अध्याकृते गृहे तहायातमश्विना यद्वाहा यज्ञम् मनवे संमिक्षतुेत्काण्ड्वस्य बोधतम् बृहस्पतिम् विश्वाहम् देवा अहम्हुमहीन्द्राविष्णोः अश्विनाः वा सुेषसा यान्वा अश्विना हुवे सुतं स सा गृहे कृता ययोरस्ति प्रणः सख्यम् देवेश्व ययोरधिप्रयज्ञाः सूरे सन्ति सूरयाः आयज्ञस्याश्वर्याविपदः सोम्यं मदु यदत्याश्विनावपाक्यत्प्राक्सो वादिने वसो यद्रुव्यं यनविरूपशे यदौ वे वागतम् यदन्तरिक्षेप तथः पुरुभुजाय त्वे मे रोदसे अनु यत्तिष्ठतो रथमया त्वमग्ने मृतपासि देव आवर्त्येष्व त्वयज्ञेष्पेट्याः त्वमसि प्रशस्यो विदथेषु सहज अग्ने रथेरधराणाम् सत्तमस्पदपत्रिषो जुज्योतिजातवेदः अदे एविरग्ने हलातेः अन्त्यजित्सन्नमः यज्ञम् मर्तस्य रिभोः नोपवेशि जातवेदः मर्ता अमर्त्यस्य देभोरिनाम मलामहे विप्रासो जातवेदसः विप्रम् विप्रासो वसे देवम् मर्तासहूतयेः अग्निङ्गेर्भिर्हवामहे आदे वत्सो मनोरमाचित्सदस्थात् आद। अग्ने त्वाङ्गामया गिरा वृत्ता हि सदृङ्गविशो विश्वानु प्रभुः समत्स्वत्वा हवामहे समत्स्वग्निमव सेवा जयन्तो हवामहे वाजेषु वाजे चित्रराधसम् रत्नो हि कमेज्योः अध्वरेषु सनाच्चहो दानम् यश्च सत्से े द्वम् विप्रय च सौभगमायजस्व इति पञ्चमाष्टकेष्टमोऽध्यायः